గోవింద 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 सर्वाण्यंगानि अंगान्यवति अवत्यथो अथो यथा अथो इत्यथो यथा सुपर्णः सुपर्ण उत्पदिश्यन् सुपर्ण इति सुपर्णः उत्पदिश्यन् शिरः उत्पदिश्यन्नित्युत्पदिश्यन् शिर उत्तमम् उत्तमं कुरुते उत्तममित्युत्तमं कुरुत एवमेव एव तत् तद्यजमानाः यजमानाः प्रजानामुत्तमाः प्रजानामिति प्रजानाम् उत्तमा भवन्ति उत्तमा इत्युत्तमाः भवन्त्यासन्ति आसन्दिमुद्गाता आसन्दिमित्यासन्दिम् उद्गाता रोहति उद्गातेत्युद्गाता आरोहति रोहति साम्राज्यम् साम्राज्यमेव साम्राज्यमिति साम्राज्यम् एव गच्छन्ति गच्छन्ति प्लेङ्खम् प्लेङ्खगुं होता होता नागस्य नागस्यैव एव पृष्ठम् पृष्ठगं रोहन्ति रोहन्ति कूर्चौ कूर्चावद्धर्यः अद्धर्यर्ब्रध्नस्य ब्रध्नस्यैव एव विष्टपम् विष्टपं गच्छन्ति गच्छन्त्येतावन्तः एतावन्तो वै वै देवलोकाः देवलोकास्तेषु देवलोका इति देवलोकाः तेष्वेव एव यथा पूर्वं प्रति यथा पूर्वमिति यथा पूर्वं प्रतिष्ठन्ति तिष्ठन्त्यथो अथो आक्रमणम् अथो इत्यथो आक्रमणमेव आक्रमणमित्याक्रमणम् एव तत् तत्सेतुं सेतुं यजमानाः यजमानाः कुर्वते कुर्वते सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्यै समष्ट्या इति समष्ट्यै अर्घ्येन वै वै सहस्रशः सहस्रशः प्रजापतिः सहस्रश इति सहस्रशः प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्रजाः असृजत ताभ्यः ताभ्य इलान्देन इलान्देनेराम् इरान्लूताः लूतामव अवारुन्ध अरुन्धयत् यदर्क्यम् अर्क्यं भवति भवति प्रजाः प्रजा एव प्रजा
इति प्राजाः एव तद्यजमानाः यजमानाः सृजन्ते सृजन्त इलान्दम् इलान्दम् भवति प्रजाभ्यः प्रजाभ्य एव प्रजाभ्य इति प्रजाभ्यः एव सृष्टाभ्यः सृष्टाभ्य गिरान् लूतामव अवरुन्धते रुन्धते तस्माद्यां समापुं सत्रवं समृद्धं क्षोधुकाः समृद्धमिति समृद्धम् क्षोधुकास्ताम् तापुं समाम् प्रजाः प्रजा इषम् प्रजा इति प्रजाः इषगुं हि ह्यासाम् आसामूर्जम् ऊर्जमाददते आददते याम् आददत इत्याददते यागुं समाम् व्यर्थमक्षोधुकाः व्यर्थमिति विरुद्धम् अक्षोधुकास्ताम् तागुं समाम् प्रजाः प्रजा इति प्रजाः न हि यासाम् आसामिषम् इषमूर्जम् ऊर्जमाददते आददत उत्क्रोधम् आददत इत्याददते उत्क्रोधम् कुर्वते उत्क्रोधमित्युते क्रोधम् कुर्वते यथा बन्धान् मुमुचाना उत्क्रोधम् कुर्वते उत्क्रोधमित्युते क्रोधम् कुर्वत एवमेव तद्यजमानाः यजमाना देवबन्धान् मुमुचानाः देवबन्धादिति देवबन्धात् मुमुचाना उत्क्रोधम् कुर्वते उत्क्रोधमित्युते क्रोधम् कुर्वत इषमूर्जम् आत्मन् दधानाः बाणः शततन्तुर्भवति शततन्तुरिति शततन्तुः भवति शतायुः पुरुषः शतायुरिति शतायुः पुरुषः शतेन्द्रिय आयुषी शतेन्द्रिय इति शत इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतिष्ठन्ति तिष्ठन्त्यादिम् धावन्त्यनभिजितस्य अनभिजितस्येत्यनभिजितस्य अभिजित्यै दुन्दुभीन् अभिजित्यावित्यभिजित्यै दुन्दुभीन् समाघ्नन्ति परमा समाघ्नन्तीति आघ्नन्ति परमा वै वा एषा वाग्या या दुन्दुभौ परमामेव वाचमव अवरुन्धते भूमिदुन्दुभिमिति भूमिदुन्दुभिम्
आघ्नन्ति घ्नन्ति या यैव एवेमाम् इमां वाक् प्रविष्टाताम् प्रविष्टेति प्रविष्टा तामेव एवाव अवरुन्धते रुन्धतेऽथो अथो इमाम् अथो इत्यथो इमामेव एव जयन्ति सर्वा वाचः वाचो वदन्ति सर्वासाम् वाचामवरुद्ध्या आर्द्रे अवरुद्ध्या इत्यवरुद्ध्यै आर्द्रे चर्मण्यायच्छेदे इन्द्रियस्य व्यायच्छेदे इति वै आयच्छेदे इन्द्रियस्यावरुद्ध्यै अवरुद्ध्या इत्यवरुद्ध्यै अन्यः क्रोशति प्राण्यः अन्यः शगुंसति यः आक्रोशति पुनाति आक्रोशतीत्याक्रोशति पुनात्येव एनान् सः स यः प्रशगुंसति भूतेषु प्रशगुंसतीति प्रशगुंसति भूतेष्वेव अन्नाद्यम् दधाति अन्नाद्यमित्यन्नाद्यम् दधाति ऋषिकृतम् च ऋषिकृतमित्यृषिकृतम् च वै वा एते देवकृतम् च देवकृतमिति देवकृतम् च पूर्वैर्मासैरव अवरुन्धते यद्भूतेच्छदा पुंसामानि भूतेच्छदामिति भूतेच्छदा सामानि उभयस्यावरुद्ध्यै यन्ति अवरुद्ध्या यन्ति वै वा एते मिथुनाद्ये ये संवत्सरमुपयन्ति संवत्सरमिति संवत्सरम् उपयन्तीत्युपयन्ति अन्तर्वेदि मिथुनौ अन्तर्वेदीत्यन्तः वेदि मिथुनौ सम्भवतः तेनैव एव मिथुनान्न नयन्ति यन्ति कर्माव भिन्दन्ति पाप्मानमेव एषामव भिन्दन्ति माप अपरात्सीर्माति अतिव्यात्सीः यात्सीरिति विद्याः आह सम्प्रतीति सम्प्रति एषाम् पाप्मानमभिन्दन्ति उदकुम्भानधिनिधाय उदकुम्भानित्युदकुम्भान् अधिनिधाय दास्यः अधिनिधायेत्यधिनिधाय दास्यो
मार्जालीयम् परिनृत्यन्ति नृत्यन्ति पदः पदो निघ्नतीः निघ्नतीरिदम् मधुम् निघ्नतीरिति निघ्नतीः इदम् मधुम् गायन्त्यः इदम् मधुमितीदम् मधुम् गायन्त्यो मधु मधु वै देवानाम् परममन्नाद्यम् अन्नाद्यम् परमम् अन्नाद्यमित्यन्नाद्यम् परममेव एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते पदः पदोनि निघ्नन्ति घ्नन्ति महीयाम् महीयामेव एवैषु येषु दधति दधतीति दधति पृथिव्यै स्वाहा स्वाहान्तरिक्षाय अन्तरिक्षाय स्वाहा स्वाहा दिवे दिवे स्वाहा स्वाहा सम्प्लोष्यते सम्प्लोष्यते स्वाहा सम्प्लोष्यत इति सम्प्लोष्यते स्वाहा सम्प्लवमानाय सम्प्लवमानाय स्वाहा सम्प्लवमानायेति सम्प्लवमानाय स्वाहा सम्प्लुताय सम्प्लुताय स्वाहा सम्प्लुतायेति सम्प्लुताय स्वाहा मेघायिष्यते मेघायिष्यते स्वाहा स्वाहा मेघायते मेघायते स्वाहा मेघायत इति मेघायते स्वाहा मेघिताय मेघिताय स्वाहा स्वाहा मेघाय मेघाय स्वाहा स्वाहा निहाराय निहाराय स्वाहा स्वाहा निहाकायै निहाकायै स्वाहा निहाकायाय निहाकायै स्वाहा प्रासचाय प्रासचाय स्वाहा स्वाहा प्रचलाकायै प्रचलाकायै स्वाहा प्रचलाकाय इति प्रचलाकायै स्वाहा विद्योतिष्यते विद्योतिष्यते स्वाहा विद्योतिष्यत इति विद्योतिष्यते स्वाहा विद्योतमानाय विद्योतमानाय स्वाहा विद्योतमानायेति विद्योतमानाय स्वाहा संविद्योतमानाय संविद्योतमानाय स्वाहा संविद्योतमानायेति संविद्योतमानाय स्वाहा स्तनयिष्यते स्तनयिष्यते स्वाहा स्वाहा स्तनयते स्तनयते स्वाहा स्वाहोग्रम् उग्रस्तनयते स्तनयते स्वाहा स्वाहा वर्षिष्यते वर्षिष्यते स्वाहा स्वाहा वर्षते वर्षते स्वाहा स्वाहाभिवर्षते अभिवर्षते स्वाहा अभिवर्षत इत्यभिवर्षते स्वाहा परिवर्षते परिवर्षते स्वाहा परिवर्षत इति परिवर्षते स्वाहा संवर्षते संवर्षते स्वाहा संवर्षत इति संवर्षते स्वाहानुवर्षते अनुवर्षते स्वाहा अनुवर्षत इत्यनुवर्षते स्वाहा शीकायिष्यते शीकायिष्यते स्वाहा स्वाहा शीकायते शीकायते स्वाहा
शीकायत इति शीकायते स्वाहा शीकिताय शीकिताय स्वाहा स्वाहा प्रोशिष्यते प्रोशिष्यते स्वाहा स्वाहा पृष्णते पृष्णते स्वाहा स्वाहा परिपृष्णते परिपृष्णते स्वाहा परिपृष्णत इति परिपृष्णते स्वाहोद्ग्रहीष्यते उद्ग्रहीष्यते स्वाहा उद्ग्रहीष्यत इत्युत् ग्रहीष्यते स्वाहोद्गृह्णते उद्गृह्णते स्वाहा उद्गृह्णत इत्युत् गृह्णते स्वाहोद्गृहीताय उद्गृहीताय स्वाहा उद्गृहीतायेत्युत् गृहीताय स्वाहा विप्लोष्यते विप्लोष्यते स्वाहा विप्लोष्यत इति विप्लोष्यते स्वाहा विप्लवमानाय विप्लवमानाय स्वाहा विप्लवमानायेति विप्लवमानाय स्वाहा विप्लुताय विप्लुताय स्वाहा विप्लुतायेति विप्लुताय स्वाहा तप्स्यते आतप्स्यते स्वाहा आतप्स्यत इत्यातप्स्यते स्वाहा तपते आतपते स्वाहा आतपत इत्यातपते स्वाहोग्रम् उग्रमातपते आतपते स्वाहा आतपत इत्यातपते स्वाहाभ्यः ऋग्भ्यः स्वाहा ऋग्भ्य इत्येभ्यः स्वाहा यजुर्भ्यः यजुर्भ्यः स्वाहा यजुर्भ्य इति यजुःभ्यः स्वाहा सामभ्यः सामभ्यः स्वाहा सामभ्य इति सामभ्यः स्वाहाङ्गिरोभ्यः अङ्गिरोभ्यः स्वाहा अङ्गिरोभ्य इत्यङ्गिरःभ्यः स्वाहा वेदेभ्यः वेदेभ्यः स्वाहा स्वाहा गाथाभ्यः गाथाभ्यः स्वाहा स्वाहा नाराशपुंसीभ्यः नाराशपुंसीभ्यः स्वाहा स्वाहा रैभीभ्यः रैभीभ्यः स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा दत्वते स्वाहा स्वाहा दन्तकाय अदन्तकाय स्वाहा स्वाहा प्राणिने प्राणिने स्वाहा स्वाहा प्राणाय अप्राणाय स्वाहा स्वाहा मुखवते मुखवते स्वाहा मुखवत इति मुखवते स्वाहा मुखाय अमुखाय स्वाहा स्वाहा नासिकवते नासिकवते स्वाहा नासिकवत इति नासिकवते स्वाहा नासिकाय अनासिकाय स्वाहा स्वाहा अक्षन्वते अक्षन्वते स्वाहा अक्षन्वत इत्यक्षन्वते स्वाहा नक्षिकाय अनक्षिकाय स्वाहा स्वाहा कर्णिने कर्णिने स्वाहा स्वाहा कर्णकाय अकर्णकाय स्वाहा स्वाहा शीर्षन्वते शीर्षन्वते स्वाहा शीर्षन्वत इति शीर्षन्वते स्वाहा शीर्षकाय शीर्षकाय स्वाहा स्वाहा पद्वते पद्वते स्वाहा पद्वत इति पद्वते स्वाहा पादकाय अपादकाय स्वाहा स्वाहा प्राणते
प्राणते स्वाहा प्राणत इति प्राणते स्वाहा प्राणते अप्राणते स्वाहा अप्राणत इत्यप्राणते स्वाहा वदते वदते स्वाहा स्वाहा वदते अवदते स्वाहा स्वाहा पश्यते पश्यते स्वाहा स्वाहा पश्यते अपश्यते स्वाहा स्वाहा शृण्वते शृण्वते स्वाहा स्वाहा शृण्वते अशृण्वते स्वाहा स्वाहा मनस्विने मनस्विने स्वाहा स्वाहा मनसे अमनसे स्वाहा स्वाहा रेतस्काय रेतस्विने स्वाहा स्वाहा रेतस्काय अरेतस्काय स्वाहा अरेतस्कायेत्य रेतः काय स्वाहा प्रजाभ्यः प्रजाभ्यः स्वाहा प्रजाभ्य इति प्रजाभ्यः स्वाहा प्रजननाय प्रजननाय स्वाहा प्रजननायेति प्रजननाय स्वाहा लोमवते लोमवते स्वाहा लोमवत इति लोमवते स्वाहा लोमकाय अलोमकाय स्वाहा स्वाहा त्वचे त्वचे स्वाहा स्वाहा त्वक्काय अत्वक्काय स्वाहा स्वाहा चर्मण्वते चर्मण्वते स्वाहा चर्मण्वत इति चर्मण्वते स्वाहा चर्मकाय अचर्मकाय स्वाहा स्वाहा लोहितवते लोहितवते स्वाहा लोहितवत इति लोहितवते स्वाहा लोहिताय अलोहिताय स्वाहा स्वाहा मागुं सन्वते मागुं सन्वते स्वाहा मागुं सन्वत इति मागुं सन्वते स्वाहा मागुंसकाय अमागुंसकाय स्वाहा स्वाहा स्नावभ्यः स्नावभ्यः स्वाहा स्नावभ्य इति स्नावभ्यः स्वाहा स्नावकाय अस्नावकाय स्वाहा स्वाहा स्थन्वते अस्थन्वते स्वाहा अस्थन्वत इत्यस्थन्वते स्वाहा नस्थिकाय अनस्थिकाय स्वाहा स्वाहा मज्जन्वते मज्जन्वते स्वाहा मज्जन्वत इति मज्जन्वते स्वाहा मज्जकाय अमज्जकाय स्वाहा स्वाहाङ्गिने अङ्गिने स्वाहा स्वाहानङ्गाय अनङ्गाय स्वाहा स्वाहात्मने आत्मने स्वाहा स्वाहानात्मने अनात्मने स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा स्वाहा त्वायुनक्ति युनक्ति सः सत्वा त्वायुनक्तु युनक्तु विष्णुः विष्णुस्त्वा त्वायुनक्तु युनक्त्वस्य अस्य यज्ञस्य यज्ञस्यर्ध्यै ऋध्यै मह्यम् मह्यगुं सन्नत्यै सन्नत्या अमुष्मै सन्नत्या इति सन्नत्यै अमुष्मै कामाय कामायायुषे आयुषे त्वा प्राणाय प्राणाय त्वा प्राणायेति प्राणाय त्वापानाय अपानाय त्वा अपानायेत्यपानाय त्वाव्यानाय यानाय त्वा यानाय
अनायेति वि अनाय ताव्युष्यै व्युष्यै त्वा व्युष्ट्या इति वि उष्ट्यै तारय्यै रय्यै त्वा राधसे राधसे त्वा घोषाय घोषाय त्वा पोषाय पोषाय त्वा राघोषाय आराघोषाय त्वा आराघोषायेत्यारात् घोषाय त्वा प्रच्युत्यै प्रच्युत्यै त्वा प्रच्युत्या इति प्रच्युत्यै त्वेति त्वा अग्नये गायत्राय गायत्राय त्रिवृते त्रिवृते राधन्तराय त्रिवृत इति त्रिवृते राधन्तराय वासन्ताय राधन्तरायेति राधन्तराय वासन्तायाष्टाकपालः अष्टाकपाल इन्द्राय अष्टाकपाल इत्यष्टाकपालः इन्द्राय त्रैष्टुभाय त्रैष्टुभाय पञ्चदशाय पञ्चदशाय बार्हताय पञ्चदशायेति पञ्चदशाय बार्हताय ग्रैष्माय ग्रैष्मायैकादशकपालः एकादशकपालो विश्वेभ्यः एकादशकपाल इत्येकादशकपालः विश्वेभ्यो देवेभ्यः देवेभ्यो जागतेभ्यः जागतेभ्यः सप्तदशेभ्यः सप्तदशेभ्यो वै रूपेभ्यः सप्तदशेभ्य इति सप्तदशेभ्यः वै रूपेभ्यो वार्षिकेभ्यः वार्षिकेभ्यो द्वादशकपालः द्वादशकपालो मित्रावरुणाभ्याम् द्वादशकपाल इति द्वादशकपालः मित्रावरुणाभ्यामानुष्टुभाभ्याम् मित्रावरुणाभ्यामिति मित्रावरुणाभ्याम् आनुष्टुभाभ्यामेकविपुंसाभ्याम् आनुष्टुभाभ्यामित्यानुस्तुभाभ्याम् एकविपुंसाभ्याम् वैराजाभ्याम् एकविपुंसाभ्यामित्येकविपुंसाभ्याम् वैराजाभ्यागुं शारदाभ्याम् शारदाभ्याम् पयस्या पयस्या बृहस्पतये बृहस्पतये पाङ्क्ताय पाङ्क्ताय तृणवाय तृणवाय शाक्वराय तृणवायेति त्रिणवाय शाक्वराय हैमन्तिकाय हैमन्तिकाय चरुः चरुः सवित्रे सवित्र आदिच्छन्दसाय आदिच्छन्दसाय त्रयस्त्रिपुंसाय आदिच्छन्दसायेत्यादि छन्दसाय त्रयस्त्रिपुंसाय रैवताय त्रयस्त्रिपुंसायेति त्रयः त्रिपुंसाय रैवताय शैशिराय शैशिराय द्वादशकपालः द्वादशकपालोदित्यै द्वादशकपाल इति द्वादशकपालः अदित्यै विष्णुपत्न्यै विष्णुपत्न्यै चरुः विष्णुपत्न्या इति विष्णुपत्न्यै चरुरग्नये अग्नये वैश्वानराय वैश्वानराय द्वादशकपालः द्वादशकपालोऽनुमत्यै द्वादशकपाल इति द्वादशकपालः अनुमत्यै चरुः अनुमत्या इत्यनुमत्यै चरुः कायः काय एककपालः एककपाल इत्येककपालः यो वै वा अग्नौ अग्नावग्निः अग्निः प्रक्रियते प्रक्रियते यः प्रक्रियत इति प्रक्रियते यश्च च सोमः सोमो राजा राजातयोः
आदित्यम् आदित्यं यत् यदग्निशोमीयः अग्निशोमीयोऽथ अग्निशोमीयगित्यग्नि सोमीयः अथैषः एष रुद्रः रुद्रो यः यश्चीयते चीयते यत् यत्सञ्चिते सञ्चितेऽग्नौ सञ्चितगिति सञ्चिते अग्नावेतानि एतानि हवीगुंषि हवीगुंषिन न निर्वपेत् निर्वपेदेशः निर्वपेदिति निवपेत् एष एव रुद्रः रुद्रो शान्तः अशान्त उपोत्थाय प्रजाम् उत्थाय प्रजाम् पशून् प्रजामिति प्रजाम् पशून् यजमानस्याभिमन्येत मन्येत यत् सञ्चितेऽग्नौ सञ्चित इति सञ्चिते अग्नावेतानि एतानि हवीगुंषि निर्वपति भागधेयेन निर्वपतीति निवपति भागधेयेनैव भागधेयेनेति भागधेयेन एवैनम् एनगुं शमयति नास्य अस्य रुद्रः रुद्रो शान्तः अशान्त उपोत्थाय प्रजाम् उत्थाय प्रजाम् पशून् प्रजामिति प्रजाम् पशूनभिमन्यते मन्यते दश हवीगुंषि भवन्ति नव वै पुरुषे प्राणानाभिः प्राणागिति प्राणाः नाभिर्दशमी प्राणानेव प्राणानिति प्राणान् एव यजमाने दधात्यथो दशाक्षरा अथो गित्यथो दशाक्षराभिराट् दशाक्षरेति दश अक्षराः विराडन्नम् विराडिति विराट् अन्नं विराट् विराजी विराडिति विराट् विराज्येव विराजीति विराजि अन्नाद्ये प्रति अन्नाद्य इत्यन्न अद्ये प्रतिष्ठति तिष्ठत्यऋतुभिः ऋतुभिर्वै ऋतुभिरित्यृतुभिः वा एष छन्दोभिस्तोमैः छन्दोभिरिति छन्दःभिः स्तोमैः पृष्ठैश्चेदव्यः चेदव्य इति इत्याहुः आहुर्यत् एतानि हवीगुंषि निर्वपत्युतुभिः निर्वपतीति निवपति ऋतुभिरेव ऋतुभिरित्यृतुभिः एवैनम् एनम् छन्दोभिस्तोमैः छन्दोभिरिति छन्दःभिः स्तोमैः पृष्ठैश्चिनुते दिशः सुशुभानेनाभिजित्याः अभिजित्या इत्यभिजित्याः इत्याहुः
कुर्यत् यदेतानि हवीगुंषि निर्वपति दिशाम् निर्वपति दिशामभिजित्या एतया एतया वै वा इन्द्रम् देवाः अयाजयन् तस्मादिन्द्रसव एतया इन्द्रसव इतीन्द्रसवः एतया मनुम् मनुष्यास्तस्मात् मनुसवः मनुसवो यथा मनुसव इति मनुसवः यथेन्द्रः इन्द्रो देवानां यथा मनुष्याणामेवं भवति यः एवं विद्वानेतया एष्ट्या यजते दिग्वदीः पुरोनुभाग्याः दिग्वदीरिति दिग्वदीः पुरोनुभाग्या भवन्ति पुरोनुभाग्या इति पुरः अनुभाग्याः भवन्ति सर्वासां दिशामभिजित्यै इत्यभिजित्यै सहस्रशीर्षं देवं विश्वाक्षरं विश्वशम्भुवम् विश्वनारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वनारायणं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तद्वन्नारायणः परः नारायणपरो ध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्द्रं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्त्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं मध्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमधः शारीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखे भास्वरः
परमेश्वरा नीलारशोकवर्तन्वी पीताभास्वत्यनूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः सब्रह्मसचिवः स हरिस्तेन्द्रः सोऽक्षरः परमस्वराय कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय